ओम भूर्भुवस्वः त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा ओम हौं जूं सः ओम भूर्भुवस्वः त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा ओम हौं जूं सः ओम भूर्भुवस्वः त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा ओम हौं जूं सः ओम भूर्भुवस्वः त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा त्र्यंबकाय नमः एकं द्वे त्रीणि चत्वारि ओम हौं जूं सः ओम भूर्भुवस्वः त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् अस्मत्पितुः मौद्गल्यसगोत्रस्य अश्विनी नक्षत्रे मेषराशौ मिथुनलग्नजातस्य हरिहरनाथशर्मा नामधेयस्य पूर्वाभाद्रा नक्षत्रे कुम्भराशौ मेषलग्नजातायाः राधाकृष्णकुमारी नाम्न्या धर्मपत्नी समेतस्य सहकुटुम्बस्य सर्वेषां मृत्योः पालय पालय आयुर्वर्धय वर्धय अपमृत्युभयं नाशय नाशय सर्वान् रोगान् नाशय नाशय सर्वेषां सहकुटुम्बसभ्यानां दीर्घायुष्मन्ताः कुरु कुरु आरोग्यवन्ताः कुरु कुरु सकल ऐश्वर्यवन्ताः कुरु कुरु सहजूं हौ ओम उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा अमृतवल्ली समेत महामृत्युंजयाय नमः एकं द्वे त्रीणि चत्वारि ओम हौं जूं सः ओम भूर्भुवस्वः त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् यजमानस्य यजमानस्य काश्यपसगोत्रस्य श्रवणा नक्षत्रे मकरराशौ सिंहलग्नजातस्य फणीन्द्रनाथशर्मा नामधेयस्य सहकुटुम्बस्य सर्वेषां मृत्योः पालय पालय आयुर्वर्धय वर्धय अपमृत्युभयं नाशय नाशय सर्वान् रोगान् नाशय नाशय सर्वेषां सहकुटुम्बसभ्यानां दीर्घायुष्मन्ताः कुरु कुरु आरोग्यवन्ताः कुरु कुरु सकल ऐश्वर्यवन्ताः कुरु कुरु सहजूं हौ ओम उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा एकं द्वे त्रीणि चत्वारि ओम हौं जूं सः ओम भूर्भुवस्वः त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् श्रीमत्याः पिल्लुट्टगोत्रवत्याः आर्द्रा नक्षत्रजातायाः कृष्णवेणी नामधेयवत्याः सौमंगल्य सौभाग्यवत्याः सहकुटुम्बायाः सहकुटुम्बस्य सर्वेषां मृत्योः पालय पालय आयुर्वर्धय वर्धय अपमृत्युभयं नाशय नाशय सर्वान् रोगान् नाशय नाशय सर्वेषां सहकुटुम्बसभ्यानां दीर्घायुष्मन्ताः कुरु कुरु आरोग्यवन्ताः कुरु कुरु सकल ऐश्वर्यवन्ताः कुरु कुरु सहजूं हौ ओम उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा अमृतवल्ली समेत महामृत्युंजयाय इमानि नमः कैलासे कमनीय रत्नखचिते कल्पद्रुमूले स्थितं कर्पूरस्फटिकेन्दु सुन्दरतनुं कात्यायनी सेवितं गङ्गोत्तुङ्गतरङ्गरञ्जितजटाभारं कृपासागरं कण्ठालङ्कृतशेषभूषणमहं मृत्युञ्जयं भावये आगत्य मृत्युञ्जय चन्द्रमौळे व्याघ्राजिनालङ्कृतशूलपाणे स्वभक्त संरक्षण कामधेनो प्रसीद विश्वेश्वर पार्वतीश हर नमः पार्वतीपतये हर हर महादेव। నా ఫోను యూట్యూబ్ పెట్టేసి